श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। समाख्या पद्धति। वन्दे विष्णुपदासक्तं तं ऋषिं तां च पादुकां यथार्था षडजित् संज्ञा मच्चित्त विजयाद्ययोः। वन्दे विष्णुपदासक्तं तं ऋषिं तां च पादुकां यथार्था षडजित् संज्ञा मच्चित्त विजयाद्ययोः। वन्दे विष्णुपदासक्तं तं ऋषिं तां च पादुकां यथार्था षडजित् संज्ञा मच्चित्त विजयाद्ययोः। द्रमिडोपनिषत् निवेश शून्याम् अपि लक्ष्मी रमणाय रोचयिष्यन् ध्रुवमाविशति स्म पादुकात्मा षडगोप स्वयमेव माननीयः। द्रमिडोपनिषत् निवेश शून्यान् अपि लक्ष्मी रमणाय रोचयिष्यन् ध्रुवमाविशति स्म पादुकात्मा षटकोप स्वयमेव माननीयः। नियतं मणिपादुके ददानः स मुनिस्ते षटकोप इत्यभिज्ञां त्वदुपाश्रित पादजातवंश प्रतिपद्यै परमाततानरूपम्। नियतं मणिपादुके ददानः स मुनिस्ते षटकोप इत्यभिज्ञां त्वदुपाश्रित पादजातवंश प्रतिपद्यै परमाततानरूपम्। मुनिना मणिपादुके त्वया च प्रतिताभ्यां षटकोप संज्ञयैव द्विदयं सकलोपजीव्यम् आसीत्। प्रथमेन श्रुति अन्यतस्तदर्थः। मुनिना मणिपादुके त्वया च प्रतिताभ्यां षटकोप संज्ञयैव द्वितयं सकलोपजीव्यम् आसीत्। प्रथमेन श्रुतिरन्यतस्तदर्थः। आकर्ण्य कर्णामृतम् आत्मवन्तः गाता सहस्रं षडगोपशूरेः मञ्जुप्रणादां मणिपादुके त्वां तदेकनामानम् अनुस्मरन्ति। आकर्ण्य कर्णामृतम् आत्मवन्तः गाता सहस्रं षडगोपशूरेः मञ्जुप्रणादां मणिपादुके त्वां तदेकनामानम् अनुस्मरन्ति। यः शब्दपर्व्यवधानतुङ्गां शेषत्वकाष्ठाम् अभजन् मुरारेः तस्यापि नामोद्वहनात् त्वयासौ लघुकृतोऽभूत् षडगोपसूरिः। यः सप्तपर्व्यवधानतुङ्गां शेषत्वकाष्ठाम् अभजन् मुरारेः तस्यापि नामोद्वहनात् त्वयासौ लघुकृतोऽभूत् षडगोपसूरिः। शय्यात्मना मधुरिपोर् असिशेषभूता पादाश्रयेण च पुनः द्विगुणीकृतं तत् भूयोऽपि भागवतशेषतया तदेव व्यङ्क्तुं पदावनि षटारि पदं पिबर्षि। शय्यात्मना मधुरिपोरतिशेषभूता पादाश्रयेण च पुनः द्विगुणीकृतं तत् भूयोऽपि भागवतशेषतया तथैव व्यङ्क्तुं पदावनि षटारि पदं पिबर्षि। पद्येन देवी षटकोपमुनिस्तवासीत् तस्यापि नामवहनान् मणिपादुके त्वं शेषि बभूव युवयोरपि शेषसायी शेषं त्वशेषम् अपि शेषपदे
स्थितं वः पद्येन देवि षट्कोपमुनिस्तवासीत् तस्यापि नाम वहनान्मणिपादुके त्वम् शेषी बभूव युवयोरपि शेषशायी शेषं त्वशेषमपि शेषपदे स्थितं वः विन्ध्यस्तम्भात् अविहत गते विश्वकाशान्त सिन्धोः कुम्भीसूनुर् असुर गबल ग्रासिन स्वैरभाषा नित्यं जाता षटरिपु तनोर् निष्पतन्ती मुखात्थे प्राचीनानां श्रुति परिषदां पादुके पूर्वघन्या विन्ध्यस्तम्भात् अविहत गते विश्वकाशान्त सिन्धोः कुम्भीसूनोरसुर गबल ग्रासिन स्वैरभाषा नित्यं जाता षटरिपु तनोर् निष्पतन्ती मुखात्थे प्राचीनानां श्रुति परिषदां पादुके पूर्वघन्या षटकोप इति समाख्या तवरंग दुरीन पादुके युक्ता सूते सहस्रम् एवं सूक्तिः स्वयमेव यन्मया भवति षटकोप इति समाख्या तवरंग दुरीन पादुके युक्ता सूते सहस्रम् एवं सूक्तिः स्वयमेव यन्मया भवति षटकोप इति समाख्या तवरंग दुरीन पादुके युक्ता सूते सहस्रम् एवं सूक्तिः स्वयमेव यन्मया भवति इति श्री पादुकासहस्रे समाख्या पद्धति द्वितीया कवितार्किक सिंहाय कल्याण गुणशालिने श्रीमते वेंकटेशाय वेदांत गुरवे नमः श्रीमते निगमान्त महादेशिकाय नमः।